सूर्यवंशभवा ये प्राधान्येन प्रकीर्तिताः येर्यं पृथिवी भुक्ता धर्मतः क्षत्रिये पुरा सूर्यस्य वंशः कथितो मया मुने समुद्गता यत्र नरेश्वरा पुरा मयोच्यमानान् शशिनः समाहिता शृणुस्व वंशेऽथ नृपान्ननुत्तमान् इति श्रीनरसिंहपुराणे सूर्यवंशकथनं नामैकविंशोऽध्यायः। अथ द्वाविंशोऽध्यायः। चंद्रवंश का वर्णन। सूत उवाच सोमवंशं शृणुष्वाथ भारद्वाज महामुने पुराणे विस्तरेणोक्तं संक्षेपात् कथयेऽधुना। आदौ तावत् ब्रह्मणो मानसः पुत्रो मरीचिर्दाक्षाण्यां कश्यपः कश्यपादादितेरादित्यः आदित्यात् सुवर्चलायां मनुः स्वरूपायां सोमः सोमात् रोहिण्यां बुधः बुधादिलायां पुरुरवाः पुरुरवस आयो रूपवत्यां नहुषः नहुषात् पितृवत्यां ययातिः ययाते शर्मिष्ठायां पुरुर्वंशादायां सम्पातिः सम्पातिर्भानुदत्तायां सार्वभौमः सार्वभौमस्य वैदेह्यां भोजः भोजस्य लिङ्गायां दुष्यन्तः दुष्यन्तस्य शकुन्तलायां भरतः भरतस्य नन्दायां अजामीढः अजमीढस्य सुदेव्यां प्रश्निः प्रश्नेरुग्रसेनायां प्रसरः प्रसरस्य बहुरूपायां शन्तनुः शन्तनुर्योजनगन्धायां विचित्रवीर्यः विचित्रवीर्यस्याम्बिकायां पाण्डुः पाण्डवकुन्तिदेव्याम् अर्जुनः अर्जुनात् सुभद्रायामभिमन्युः अभिमन्योरुत्तरायां परीक्षितः परीक्षितस्य मातृवत्यां जनमेजयः जनमेजयस्य पुण्यवत्यां शतानीकः शतानीकस्य पुष्पवत्यां सहस्रानीकः सहस्रानीकस्य मृगवत्यामुदयमनः तस्य वासवदत्तायां नरवाहनः नरवाहनस्याश्वमेधायां क्षेमकः क्षेमकान्ता पाण्डवा सोमवंशो निवर्तते य इदं शृणुयान्नित्यं राजवंशमनुत्तमं सर्वपापविशुद्धात्मा विष्णुलोकं स गच्छति यश्चेदं पठति नित्यं श्राद्धे वा श्रावयेत् पितॄन् वंशानुकीर्तनं पुण्यं पितॄणां दत्तमक्षयम् राज्ञां हि सोमस्य मया तवेरिता वंशानुकीर्ते द्विजपापनाशिनी शृणुस्व विप्रेन्द्रमयोच्यमानं मन्वन्तरं चापि चतुर्दशाख्यम् इति श्रीनरसिंहपुराणे सोमवंशानुकीर्तनं नाम द्वाविंशोऽध्यायः। अथ त्रयोविंशोऽध्यायः। 14 मनवंतरों का वर्णन। सूत उवाच प्रथमं तावत् स्वायंभुवं मन्वन्तरं तत्स्वरूपं कथितं सर्गादौ स्वारिचिषो नाम द्वितीयो मनुः तस्मिन् स्वारोचिषे मन्वन्तरे विपश्चिन्नाम देवेन्द्रः पारावता सतुषिता देवाः ऊर्जस्तम्भ सुप्राणो दन्तो निर्षभो वरीयानश्वरः सोमः सप्तर्षयश्चैवं किं पुरुषाद्याः स्वारोचिषस्य मनोपुत्रा राजानो भवन्ति तृतीय उत्तमो नाम मनुः सुधामानः सत्याः शिवाः प्रतर्दना वंशवर्तिनश्च देवाः पञ्चेते 12 गणाः तेषां सुशान्तिन्द्रिन्दः वन्द्या सप्तर्षयो भवन् अत्र परशुचित्राद्या मनुः सुताः चतुर्थस्तामसो नाम मनुः तत्र मन्वन्तरे सुराः पराः सत्याः सुधियश्च 27 गणाः तत्र भुषुण्डे नाम देवेन्द्रः हिरण्यरोमा देवश्रेरुर्ध्वबाहुर्देवबाहुः
सुधामा पर्जन्यो मुनिरित्येते सप्तर्षयः ज्योतिर्धामा पृथुः काश्योऽग्निर्धनक इत्येते तामसस्य मनोपुत्रा राजानः पञ्चमो नाम रैवतो मनुः तस्यान्तरे मिता निरता वैकुण्ठा सुमेधसा इत्येते देवगणाश्चतुर्दशका गणाः असुरान्तको नाम देवेन्द्रः सप्तकाद्या मनोसुता राजानो वै बभूवुः शान्तः शान्ताभयो विद्वांस्तपस्वी मेधावे सुतपाः सप्तर्षयो भवन् षष्ठश्चाक्षुषो नाम मनुः पुरुषतद्युम्ना प्रमुखास्तस्य स्तुता राजानः सुशान्ता अप्याप्रसूता भव्या प्रथिताश्च महानुभावा लेखाद्याः पञ्चैते ह्यष्टका गणास्तत्र देवाः तेषामिन्द्रो मनोजवः मेधा सुमेधा विरजा हविष्मानुत्तमो मतिमान् नाम्ना सहिष्णुश्चैते सप्तर्षयः सप्तमो वैवस्वतो मनुः साम्प्रतं वर्तते तस्य पुत्रा इक्ष्वाकुप्रभृतयः क्षत्रिया भूभुजः आदित्यविश्ववसुरुद्राद्या देवा पुरन्दरोत्रा देवेन्द्रः वसिष्ठस्कश्यपोत्रिर्जमदग्नागिर्गौतमविश्वामित्रभारद्वाजाः सप्तर्षयो भवन्ति भविष्याणि मन्वन्तराणि कथ्यन्ते तद्यथा आदित्यात् संज्ञायां जातो यो मनुः पूर्वोक्तच्छायायामुत्पन्नो मुनर्द्वितीयः स तु पूर्वजस्य सावर्णस्य मन्वन्तरम् सावर्णिकमष्टमं शृणु मनुः सावर्णकोष्ठमो भविता तत्र सुतपाद्या देवगणस्तेषां बलिरिन्द्रो भविता दीप्तिमान् गालवो नाम कृपद्रोणेभ्यासऋष्यशृङ्गाश्च सप्तर्षयो भवितारः विराजोर्वरेय निर्मोकाद्या सावर्णस्य मनोसुता राजानो भविष्यन्ति नवमो दक्ष सावर्णिर्मनो भविता धृतिकीर्तिर्दीप्तिः केतुः पञ्चहस्तो निरामयः पृथुश्रवाद्या दक्ष सावर्णा राजानोऽस्य मनोः पुत्राः मरीचिर्गर्भाः सुधर्माणो हविष्मन्तस्तत्र देवताः तेषामिन्द्रोद्भुतः सवनः कृत्तिमान् हव्यो वसुमेधातिथिर्ज्योतिष्मान् नित्येते सप्तर्षयः दशमो ब्रह्म सावर्णिर्मनुर्भविता विरुद्धादयस्तत्र देवाः तेषां शान्तिरिन्द्रः हविष्मान् सुकृतिः सत्यस्तपोमूर्तिर्नाभागः प्रतिमोकः सप्तकेतुरित्येते सप्तर्षयः सुक्षेत्र उत्तमो भूरिषेणादय ब्रह्म सावर्णिपुत्रा राजानो भविष्यन्ति एकादशे मन्वन्तरे धर्म सावर्णिको मनुः सिंहवानादयो देवगणा तेषां दिवस्पतिरिन्द्रः निर्मोहस्तत्त्वदर्शी निकम्पो निरुत्साहो धृतिमान् रुच्च इत्येते सप्तर्षयः चित्रसेन विचित्राद्या धर्म सावर्णिपुत्रा मनुः कृतधामा तत्रेन्दौ हरितारोहिताः सुमनसः सुकर्माणः सुतपाश्च देवाः तपस्वी चारुतपास्तपो मूर्तिस्तपो रतिस्तपो धृतिस्ज्योतिस्तप इत्येते सप्तर्षयः देववान् देवश्रेष्ठाद्यास्तस्य मनो सुता भूपाला भविष्यन्ति त्रयोदशो रुचिर्नाम मनुः स्रग्वे बाणः सुधर्मा प्रभृतयो देवगणाः तेषामिन्द्रर्षभो न भविता निश्चितोऽग्नितेजा वपुष्मान् दृष्टो वारुणिर्हविष्मान् नहुषो भव्य इति सप्तर्षयः सुधर्मा देवानेकादयस्तस्य मनोपुत्रा पृथिवीध्वरा भविष्यन्ते भौमश्चतुर्दश मनुर्भविता सुरुचिस्तत्रेन्द्रचक्षुष्मन्तः पवित्राः कनिष्ठाभा देवगणाः अग्निबाहुः शुचे शुक्रमाधव शिवा भीमजितश्वासा इत्येते सप्तर्षयः उरुगम्भीरब्रह्माद्यास्तस्य मनोसुता राजानः एवं ते चतुर्दश मन्वन्तराणि कथितानि
राजानश्चरैर्यं वसुधा पाल्यते। मनुः सप्तर्षयो देवा भूपालश्च मनोसुताः मन्वन्तरे भवन्त्येते शक्रायैश्चावाधिकारिणः। 14 गतैर्मन्वन्तरैर्द्विजः सहस्रयुगपर्यन्तः कालो गच्छति वासरः। तावत् प्रमाणा च निशा ततो भवति सप्तमः। ब्रह्मरूपधरश्चेते सर्वात्मा नृहरे स्वयं त्रैलोक्यमखिलं ग्रस्ता भगवानादेकृद्विभुः। स्वमायामस्थितो विप्र सर्वरूपे जनार्दनः। अथ प्रबुद्धो भगवान् यथा पूर्वं तथा पुनः युगव्यवस्थां कुरुते सृष्टिं च पुरुषोत्तमः। एते तवोक्ता मनवो मराश्च पुत्राश्च भूपा मुनयश्च सर्वे विभूतयस्तस्य स्थितो स्थितस्य तस्यैव सर्वं त्वहवेः विप्रः। इति श्रीनरसिंहपुराणे 23 अथ 24तमोऽध्यायः। सूर्यवंश राजा इक्ष्वाकु का भगवत प्रेम, उनका भगवत दर्शन के हेतु तपस्या के लिए प्रस्थान। श्री सूत उवाच अथ परं प्रवक्ष्यामि वंशानुचरितं शुभं शृण्वतामपि पापघ्नं सूर्यसोमनृपात्मकं। सूर्यवंशोद्भवो यो वै मनुपुत्र पुरोदितः इक्ष्वाकुर्नाम भूपाल चरितं तस्य मे शृणु। आसीत् भूमौ महाभाग पुरी दिव्या सुशोभना सरयोतीरमासाद्य अयोध्या नाम नामतः। अमरावत्यतिशया 30 योजनजालिनी हस्त्यश्वरत्थपत्यौघै द्रुमे कल्पद्रुमे प्रभै प्रकाराट्टप्रलोतेभिः तोरणे काञ्चन प्रभै विराजमाना सर्वत्र सुविभक्तश्चतुष्पथाः अनेकभूमि प्रासादा बहुभाण्डस्तु विक्रया पद्मोत्पलस्तु भैस्तोये वापेभिरुपशोभिताः देवायतनैर्दिव्यै वेदघोषश्च शोभिता वीणा वेणुमृदङ्गश्च शब्दैरुत्कृष्टकैर्युता शालैस्तालैर्ननाकैरै पनसामलजम्बुकै तथैवाम्रकपित्थाद्यै रशोकैरुपशोभिता आरामैर्विविधैर्युक्ता सर्वत्र फलपादपै मल्लिका मालते जाते पाटलानागचम्पकै करवीरै कर्णिकारै केतकीभिरलङ्कृता कदले लवले जाते मातुलुङ्गमहाफलै क्वचित् चन्दनगन्धाद्यै नारङ्गैश्च सुशोभिता नित्योत्सवप्रमुदिता गीतवाद्यविचक्षणै नरनारेभिराड्याभिः रूपद्रविणपेक्षणौ नानाजनपदाकीर्णां पताकाध्वजशोभिता देवतुल्यप्रभायुक्तै नृपपुत्रश्च संयुताः स्वरूपाभिर्वरस्त्रेभिः देवस्त्रीभिरिवावृता विप्रै सत्कविभुर्युक्ता बृहस्पतिसमप्रभैः वाणिज्यनस्तथा पौरै कल्पवृक्षवरैर्युता अश्वैरुच्चैस्रवस्तुल्यै दन्तिभिर्दिग्गजैरिव इति नानाविधैर्भावै रयोध्येन्द्रपुरे समा तां दृष्ट्वा नारदश्लोकं सभामध्ये पुरोक्तवान् स्वर्गं वै सृजमानस्य वृद्धं स्यात् पद्मजन्मनः जातायोध्याधिका स्वर्गात् कामभोगसमन्विता तामावसदयोध्यां तु स्वाभिषिक्तो महीपतिः जितवान् सर्वभूपालान् धर्मेण समहाबलः माणिक्यमुकुटैर्युक्तै राजभिर्मण्डलाधिपै नमद्भिर्भक्तिभीतिभ्यां पादौ तस्य किणीकृतौ इक्ष्वाकुरक्षतपबल सर्वशास्त्रविशारदः तेजसेन्द्रेण सदृशो मनोसूनुः प्रतापवान् धर्मतो न्यायतश्चैव वेदज्ञर्ब्रह्मणैर्युतः
पालयामास धर्मात्मा असमुद्रां महीमिमाम् अस्त्रिर्जिगाय सकलान् संयोगे भूपतिन् बले अवजित्यस्तु तीक्ष्णस्तु तन्मण्डलमथाहरत् जितवान् परलोकांश्च क्रतुभिर्भूरिदक्षिणैः दानैश्च विविधैः ब्रह्मन् राजिक्ष्वाकुः प्रतापवान् बाहुद्वयेन वसुधां जिह्वाग्रेण सरस्वतीं बभार पद्मामुरसा भक्तिं चित्तेन माधवे संतिष्ठतो हरेरूपम् उपविष्टं च माधवं शयानमप्यनन्तं तु कारयित्वा पटेमलं त्रिकालं त्रयमाराध्य रूपं विष्णुर्महात्मनः गन्धपुष्पादिभिर्नित्यं रेमे दृष्ट्वा पटे हरिं कृष्णं तं कृष्णमेघाभं भुजगेन्द्रनिवासिनं पद्माक्षं पेतवासं च स्वप्नेष्वपि च दृष्टवान् चकार मेघे तद्वर्णे बहुमानं मतिं नृपः पक्षपातं च तन्नाम्ने मृगे पद्मे च तादृशे दिव्याकृतिं हरे साक्षात् द्रष्टुं तस्य महीभृतः अतेव तृष्णा सञ्जाता अपूर्वैव हि सत्तमा तृष्णायां तु प्रविद्धायां मनसैव हि पार्थिवः चिन्तयामास मतिमान् राज्यभोगमसारवत् वेश्मदारसुतक्षेत्रं सन्न्यस्तं येन दुःखदं वैराग्यज्ञानपूर्वेण लोकेऽस्मिन् नास्ति तत्समः इत्येवं चिन्तयित्वा तु तपस्यासक्तचेतनः वसिष्ठं परिपप्रच्छ तत्रोपायं पुरोहितं तपोबलेन देवेशं नारायणमजं मुने द्रष्टुमिच्छाम्यहं तत्र उपायं तं वदस्व मे इत्युक्ता प्राह राजानं तपस्यासक्तमानसं वसिष्ठः सर्वधर्मज्ञः सदा तस्य हिते रतः यदेच्छसि महाराज द्रष्टुं नारायणं परं तपसा सुकृतेनेह आराधय जनार्दनं केनाप्यतप्त तपसा देवदेवो जनार्दनः द्रष्टुं न शक्यते जात तस्मात् तं तपसार्चय पूर्वदक्षिणदिग्भागे सरयूतीरगे नृपः गोलव प्रमुखानां च ऋषीणामस्ति चाश्रमः पञ्चयोजनमध्वानं स्थानमस्मात्तु पावनं नानाद्रुमलताकीर्णं नानापुष्पसमाकुलम् स्वमन्त्रिणि महाप्राज्ञे नीतिमत्यर्जुने नृप स्वराज्यभारं विन्यस्य कर्मकाण्डमपि द्विजः स्तुताराध्य गणाध्यक्षम् इतो वज्रविनायकं तपसिद्ध्यर्थमन्विच्छ तस्मात् तत्र तपः कुरु तापसं वेषमास्थाय शाकमूलफलाशनः ध्यायन्नारायणं देवम् इमं मन्त्रं सदा जप ॐ नमो भगवते वासुदेवाय एष सिद्धिकरो मन्त्रो द्वादशाक्षरसंज्ञितः जप्त्वैनं मुनयः सिद्धिं परां प्राप्ता पुरातनाः गत्वा गत्वा निवर्तन्ते चन्द्रसूर्यादयो ग्रहाः अद्यापि न निवर्तन्ते द्वादशाक्षरचिन्तकाः बाह्येन्द्रियं हृदि स्थाप्य मनः सूक्ष्मे परात्मनिः नृपसञ्जपतन्मन्त्रं द्रष्टव्यो मधुसूदनः इति ते कथितोपायो हरिप्राप्तिस्तपः कृतो पृच्छता साम्प्रतं भूयो यदिच्छसि कुरुष्व तत् इत्येवमुक्तो मुनिना स राजा राज्यं भुवो मन्त्रिवरे समर्प्य स्तुता गणेशं सुमनोभिरर्च गतः पुरा स्वात्तपसे धृतात्मा इति श्रीनृसिंहपुराणे इक्ष्वाकुचरित्रे चतुर्विंशोऽध्यायः। अथ पंचविंशोऽध्यायः। इक्ष्वाकु की तपस्या और ब्रह्मा जी द्वारा विष्णु प्रतिमा की प्राप्ति। भरद्वाज उवाच कथं स्तुतो गणाध्यक्ष तेन राज्ञा महात्मना यथा तेन तपस्तप्तं
तन्मे वद महामते। सूत उवाच चतुर्थे दिवसे राजा स्नात्वा त्रिश्रवणं द्विजा रक्ताम्बरधरो भूत्वा रक्तगन्धानुलेपनः सुरक्ताकुसुमिर्हृद्यै विनायकमथार्चयत् रक्तचन्दनतो येन स्नानपूर्वं यथा विधिः विलिप्य रक्तगन्धेन रक्तपुष्पै प्रपूजयत् ततोऽसौ दत्तवान् धूपम् आज्ययुक्तं सचन्दनं नैवेद्यं चैव हारिद्रं गुडखण्डघृतप्लुतम् एवं सुविधिना पूज्य विनायकमथस्तवेत्। इक्ष्वाकुरुवाच नमस्कृत्य महादेवं स्तोष्येऽहं तं विनायकं महागणपतिं शूर मजितं ज्ञानवर्धनम् एकदन्तं द्विदन्तं च चतुर्दन्तं चतुर्भुजं त्र्यक्षं त्रिशूलहस्तं च रक्तनेत्रं वरप्रदम् आम्बिकेयं शूर्पकर्णं प्रचण्डं च विनायकम् आरक्तं दण्डिनं चैव वह्निवक्त्रं हुतप्रियम् अनिर्चितो विघ्नकरः सर्वकार्येषु यो नृणां तं नमामि गणाध्यक्षं भीममुग्रमुमासुतं मदमत्तं विरूपाक्षं भक्तविघ्ननिवारकं सूर्यकोटे प्रतीकाशं भिन्नाञ्जनसमप्रभं बुद्धं सुनिर्मलं शान्तं नमस्यामि विनायकं। नमस्तु गजवक्त्राय गणानां पतये नमः मेरुमन्दररूपाय नमः कैलासवासिने विरूपाय नमस्तेस्तु नमस्ते ब्रह्मचारिणे भक्तस्तुताय देवाय नमस्तुभ्यं विनायकः। त्वया पुराणपूर्वेषां देवानां कार्यसिद्धये गजरूपं समास्थाय त्रासिता सर्वदानवाः ऋषीणां देवतानां च नायकत्वं प्रकाशितं यतस्ततः सुरैरग्रे पूज्यसे त्वं भवात्मजा। त्वामाराध्यं गणाध्यक्षं सर्वज्ञं कामरूपिणं कार्यार्थं रक्तकुसुमै रक्तचन्दनवारिभिः रक्ताम्बरधरो भूत्वा चतुर्थ्यामर्चये जपेत् त्रिकालमेककालं वा पूजये नियताशनः राजानं राजपुत्रं वा राजमन्त्रीं नमेव च राज्यं च सर्वविघ्नेश वशं कुर्यात् सराष्ट्रकम् अविघ्नं तपसो मह्यं कुरु नो मे विनायक। मयेत्थं संस्तुतो भक्त्या पूजितश्च विशेषतः यत्फलं सर्वतीर्थेषु सर्वयज्ञेषु यत्फलं तत्फलं पूर्णमाप्नोति स्तुता देवं विनायकम्। विषमं न भवेत् तस्य न च गच्छेत् पराभवम् न च विघ्नो भवेत् तस्य जातो जातिस्मरो भवेत्। य इदं पठते स्तोत्रं षड्भिर्मासैर्वरं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः। सूत उवाच एवं स्तुता पुरा राजा गणाध्यक्षं द्विजोत्तम तापसं वेषमास्थाय तपश्चर्तुं ततो वनम् उत्सृज्य वस्त्रं नागवत् सदृशं बहुमूल्यकम् कठिनां त्वचं वाक्षीं कट्यां धत्ते नृपोत्तमः तथा रत्नानि दिव्यानि वलयानि निरस्यतु अक्षसूत्रमलङ्कारं फले पद्मस्य शोभनं ततोत्तमाङ्गे मुकुटं रत्नहाटकशोभितं त्यक्त्वा जटाकलापं तु तपोर्थे बिभ्रयान् नृपः कृत्वेत्थं स तपोवेशं वसिष्ठोक्तं तपोवनं प्रवेश्य च तपस्तेपे शाकमूलफलाशनः ग्रीष्मे पञ्चाग्निमध्यस्थो तपत्काले महातपाः वर्षाकाले निरालम्बो हेमन्ते च सरोजले इन्द्रियाणि समस्तानि नियम्य हृदये पुनः मनो विष्णो समावेश्य
मन्त्रं वेद्वादशाक्षरं जपतो वायुभक्षस्य तस्य राज्ञो महामनः आविर्बभूव भगवान् ब्रह्मा लोकपितामहः तमागतमथालोक्य पद्मयोनिं चतुर्मुखं प्रणम्य भक्तिभावेन स्तुत्या च पर्यतोषयत् नमो हिरण्यगर्भाय जगत्त्रष्टे महात्मने वेदशास्त्रार्थविदुषे चतुर्वक्त्राय ते नमः इति स्तुतो जगत्त्रष्टा ब्रह्मा प्राह नृपोत्तमं तपस्याभिरतं शान्तं त्यक्तराज्यं महासुखं ब्रह्मोवाच लोकप्रकाशको राजन् सूर्यस्तव पितामहः मुनीनामपि सर्वेषां सदा मान्यो मनुः पिता कृतवन्तो तपः पूर्वं तीव्रं पितृपितामहो किमर्थं राज्यभोगं तु त्यक्त्वा सर्वं नृपोत्तम तपः करोषि घोरं त्वं समाचक्ष्व महामते इत्युक्तो ब्रह्मणा राजा तं प्रणम्याब्रवीद्वचः द्रष्टुमिच्छंस्तपश्चर्या बलेन मधुसूदनं करोम्येवं तपो ब्रह्मन् शङ्खचक्रगदाधरम् इत्युक्ता प्राह राजानं पद्मजन्ना हसन्निव न शक्यस्तपसा द्रष्टुं त्वया नारायणो विभुः मादृशैरपि नो दृष्ट्या केशवक्लेशनाशनः पुरातनीं पुण्यकथां कथयामि निबोध मे निशान्ते प्रलये लोकान् निनीह्य कमलेक्षणः अनन्तभोगशयने योगनिन्द्रां गतो हरिः सनन्दनाद्ये मुनिभिः स्तूयमानो महामते तस्य सुप्तस्य नाभोतो महत्पद्मम् अजायत तस्मिन् पद्मे शुभे राजन् जातोऽहं वेदवित्पुरा ततो भूत्वा तथो दृष्टे दत्तवान् कमलेक्षणम् अन्तर्भोगपर्यङ्के भिन्नाञ्जननिभं हरिम् अतस्थित् कुसुमाभासं शयानं पेतवाससं दिव्यरत्नविचित्राङ्गं मुकुटेन विराजितं कुन्देन्दुसदृशाकारम् अनन्तं च महामते सहस्राफणमध्यस्थे मणिभिर्दीप्तमत्तरं छत्रमाणं तु तं दृष्ट्वा पुनस्तत्र न दृष्टवान् दुःखेन महताविष्टो बभूवाहं नृपोत्तमा ततो न्यवातरं तस्मात् पद्मनालं समाश्रितः कौतूहलेन तं द्रष्टुं नारायणमनामयम् ततस्त्वन्विष्य राजेन्द्र स्वलिलान्ते न दृष्टवान् श्रेषं पुनस्तमेवाहं पद्ममाश्रित्य चिन्तयन् तद्रूपं वासुदेवस्य द्रष्टुं तेऽपि महत्तपः ततो मामन्तरिक्षस्था वागुवाचा शरीरिणि वृथा किं क्लिश्यते ब्रह्मन् साम्प्रतं कुरु मे वच न दृश्यो भगवान् विष्णु तपसा महतापिते सृष्टिं कुरु तदा ज्ञप्तो यदि द्रष्टुं मिहिच्छसे शुद्धस्फटिकसङ्काश नागपर्यङ्कशायिनं यद्दृष्टं शाङ्गिणो रूपं भिन्नाञ्जनसमप्रभं प्रतिभान्यतं रूपं विमानस्थं महामते भज नित्यमनालस्त्य ततो द्रक्ष्यसि माधवं तयेत्थं चोदितो राजा त्यक्त्वा तप्तमनुक्षणं सृष्टवान् लोकभूतानां सृष्टिं सृष्ट्वा स्थितस्य च आविर्बभूव मनसे विश्वकर्मा प्रजापतिः अनन्तः कृष्णयोस्तेन द्वे रूपे निर्मिते शुभे विमानस्थो यथा पूर्वं मया दृष्टो जले नृपा तथैव तं ततो भक्त्या सम्पूज्याहं हरिं स्थितः तत्प्रसादात् तपश्रेष्ठं मया ज्ञानमनुत्तमं लब्ध्वा मुक्तिं च पश्यामि अविकारक्रियासुखं तदहं ते प्रवक्ष्यामि हितं नृपवरेश्वर विसृज्य ते तपघोरं पुरीं वज्र निजां नृप
प्रजानां पालनं धर्म तपश्चैव महीभृताम् विमानं प्रेषयिष्यामि सिद्धद्विजगणान्वितं तत्राराध्यय देवेशं बाह्यार्थैरखिले शुभे नारायणमनख्याख्ये शयानं क्रतुभिर्यजन् निष्कामो नृपशार्दूलं प्रजाधर्मेण पालय प्रसादाद् वासुदेवस्य मुक्तिस्ते भविता नृप इत्युक्त्वा तं जगामाथ ब्रह्मलोकं पितामहः इक्ष्वाकुश्चिन्तयान्नास्ते पद्मयोनिवचो द्विजा आविर्बभूव पुरतो विमानं तन्महीभृतः ब्रह्मदत्तं द्विजयुतं माधवानन्तयो शुभं तं दृष्ट्वा परया भक्त्या नत्वा च पुरुषोत्तमम् ऋषीन् प्रणम्य विप्रांश्च तदादाय ययौ पुरीं पौरजनश्च नारेभिः दृष्टः शोभासमन्वितै लाजा विनिक्षिपद्भिश्च नीतो राजा स्वकं गृहं स्वमन्दिरे विशाले तु विमानं वैष्णवं शुभं संस्थाप्याराधयामास तैर्द्विजैरर्चितं हरिं महेशा शोभनायास्तु दृष्ट्वा तु हरिचन्दनं मालां कृत्वा सुगन्धाढ्यां प्रीतिस्तस्य बवर्धः पौराकर्पूरश्रीखण्डं कुङ्कुमाद्याग्गुरुं तथा कृष्णं विशेषतो वस्त्रं महिषाख्यं च गुग्गुलं पुष्पाणि विष्णुयोग्यानि ददुरानीय भूपतेः विमानस्थं हरिं पूज्य गन्धपुष्पादिभिक्रमात् त्रिसन्ध्यं परया भक्त्या जपे स्तोत्रैश्च विष्णवे गीतै कोलाहलै शब्दै शङ्खवादित्रनादितै प्रेक्षणैरपि शास्त्रोक्तै प्रीतैश्च निशिजागरै कारयामास सुचिरम् उत्सवं परमं हरेः योगैश्च तोषयित्वा तं सर्वदैवमयं हरिं निष्कामो दानधर्मैश्च परं ज्ञानमवाप्तवान् यजनयज्ञं महीरक्षन् सकुर्वन् केशमार्चनम् उत्पाद्य पुत्रान् पितॄर्थं ध्यानात् त्यक्त्वा कलेवरं ध्यायन् वै केवलं ब्रह्म प्राप्तवान् वैष्णवं पदम् अजं विशोकं विमलं विशुद्धं शान्तं सदानन्दचिदात्मकं तथा विहाय संसारमनन्तदुःखं जगाम तद्विष्णुपदं हि राजा इति श्रीनरसिंहपुराणे इक्ष्वाकुचरिते पञ्चविंशोऽध्यायः। अथ षड्विंशोऽध्यायः। इक्ष्वाकु की संतति का वर्णन। श्री सूत उवाच इक्ष्वाकुर्विपुक्षि नाम पुत्रः स तु सिद्धे पितरि महर्षेभिरभिषिक्तो धर्मेण पृथिवीं पलायन् विमानस्थमनन्तभोगशायिनमच्युतमाराध्य यागैरपि दैवान्निष्ट्वा स्वपुत्रं राज्ये सुबाहुमभिषिच्य देवमारुरोह सुबाहुर्भ्राजमानादुद्योतोऽभिगीयते स तु सप्तद्वीपां पृथिवीं धर्मेण पालयित्वा भक्तिं परां नारायणे पितामहवत्कृत्वा क्रतुभिर्भूरिदक्षिणैर्यज्ञेश्वरं निष्कामेन मनस्तृष्ट्वा नित्यं निरञ्जनं निर्विकल्पं परं ज्योतिरमृताक्षरं परमात्मस्वरूपं ध्यात्वा हरिमनन्ता च परमाराध्य स्वर्गलोकं गतः तस्य युवनाश्वो युवनाश्वस्य च मान्धाता पुत्रोऽभवत् स चाभिषिक्तो महर्षिभिर्निसर्गदेव विष्णुभक्तोऽनन्तशयनमच्युतं भक्त्याराधयन् यागैश्च विविधैरिष्ट्वा सप्तद्वीपवतीं पृथिवीं परिपाल्य दिवं गतः यस्तेष श्लोको गीयते यावत् सूर्य उदेति यावच्च प्रतितिष्ठति स्म सर्वं तद्यौवनाश्वस्य मां धातु क्षेत्रमुच्यते तस्य पुरकुश्यो भवत्येन दैवा ब्राह्मणाश्च यागदानैः सन्तुष्टाः
पुरुकुष्याद्दृशदो दृशदादभिशम्भुः अभिशम्भुर्दारुणो दारुणात् सगरः सगराध्यश्वो हर्यश्वाद्धरितो हारिताद्रोहिताश्वः रोहिताश्वादंशुमान् अंशुमतो भगीरथः येन महता तपसा पुरा दिवो गंगा अशेषकल्मषनाशिनी चतुर्विध पुरुषार्थदायिनी भुवमानीता अस्ति शर्करा भूताः कपिला महर्षिर्निग्धश्च गुरवः सगराख्या गंगा तो संस्पृष्टा दिव्यमारोपिताः भगीरथात् सौदासः सौदासात् सत्तत्रवः सत्रसवादरण्य नरण्यात् दीर्घबाहुः दीर्घबाहो रजो जादशरथ तस्य गृहे रावण विनाशार्थं साक्षान्नारायणोऽवतीर्णो रामः ततो पितृवचनात् भ्रातृभार्या सहितो दण्डकारण्यं प्राप्य तपश्चचार वने रावणापहृतभार्यो भ्रात्रा सह दुःखितो नेककोटिवानरनायक सुग्रीव सहायो महोदधो सेतुं निबध्य तैर्गत्वा लङ्कां रावणं देवकण्टकं सा बान्धवं हत्वा सीतामादाय पुनरयोध्यां प्राप्य भरताभिषिक्तो विभीषणाय लङ्काराज्यं विमानं वा दत्त्वा तं प्रेषयामास स तु परमेश्वरो विमानस्थो विभीषणेन नीयमानो लङ्कायामपि राक्षसपुर्यां वस्तुमनिच्छन् पुण्यारण्यं तत्र स्थापितवान् तन्निरीक्ष्य तत्रैव महाहिभोगशयने भगवान् शेते सोऽपि विभीषणस्तत्तद्विमानं नेतुमसमर्थः तद्वचनात् स्वां पुरीं जगाम नारायणसन्निधानमहद्वैष्णवं क्षेत्रम् अभवदद्यापि दृश्यते रामल्लवो लवात् पद्मः पद्माद्ऋतुपर्णा ऋतुपर्णादस्त्रपाणिः अस्त्रपाणे शुद्धोदनः शुद्धोदनाद्बुधः बुधाद्वंशो निवर्तते एते महीपारविवंशजास्तव प्राधान्यतस्ते कथिता महाबलाः पुरातनिरये वसुधा प्रपालिता यज्ञक्रियाभिश्च दिवोकसे नृपै इति श्रीनरसिंहपुराणे सूर्यवंशानुचरितं नाम षड्विंशोऽध्यायः। अथ सप्तविंशोऽध्यायः। चंद्रवंश का वर्णन। सूत उवाच अथ सोमवंशोद्भवानां भूभुजां संक्षेपेण चरितम् उच्यते। आदौ तावत् समस्तं त्रैलोक्यं कुक्षो कृत्वा एकार्णवे महंवसि नागभोगशयने ऋङ्मयो यजुर्मय साममयोऽथर्वमयो भगवन्नारायणो योगनिन्द्रां समारेभे तस्य सुप्तस्य नाभो महापद्मम् अजायत तस्मिन् पद्मे चतुर्मुखो ब्रह्माभवत् तस्य ब्रह्मणो मानसः पुत्रोऽत्रिभवत् अत्रेरनसूयायां सोमः सतो प्रजापतिर्दक्षस्य त्रयस्त्रिंशत् कन्या रोहिण्याद्या भार्यार्थं गृहीत्वा प्रियायां ज्येष्ठायां विशेषात् प्रसन्नमनाः रोहिण्यां बुधं पुत्रमुत्पादयामास। बुधोऽपि सर्वशास्त्रज्ञः प्रतिष्ठाने पुरे वसत् इलायां पुरुरवसं पुत्रमुत्पादयामासः। तस्यातिशयरूपान्वितस्य स्वर्गभोगान् विहाय उर्वशी बहुकालं भार्या बभूव। पुरूरवसः उर्वश्यामायोः पुत्रो जज्ञे स तु राज्यं धर्मतः कृत्वा दिवमारुरोह। आयोरूपवत्यां नहुषः पुत्रो भवत येनेन्द्रत्वं प्राप्तम्। नहुषस्यापि पितृमत्यां ययातिः यस्य वंशजा वृष्णयः ययाते शर्मिष्ठायां पुरुरभवत्। पुरुर्वंशदायां संयातिः पुत्रो भवत् यस्य पृथिव्यां सम्पन्ना सर्वे कामाः। संयातिर्भानुदत्तायां सार्वभौमः
स तु सर्वां पृथिवीं धर्मेण परिपालयन् नरसिंहः भगवन्तमाराध्य यागदानै सिद्धिमाप तस्य सार्वभौमस्य वैदेह्यां भोजः यस्य वंशे पुरा देवासुरसङ्ग्रामे विष्णुचक्रहतः कालनेमिः कंसो भूत्वा विष्णुवंशजेन वासुदेवेन घातितो निधनं गतः तस्य भोजस्य कलिङ्गायां दुष्यन्तः स तु नरसिंहं भगवन्तम् आराध्य तत्प्रसादान् निष्कण्टकं राज्यं धर्मेण कृत्वा दिवं प्राप्तवान् दुष्यन्तस्य शकुन्तलायां भरतः स तु धर्मेण राज्यं कुर्वन् क्रतुभिर्भूरिदक्षिणै सर्वदेवतामयं भगवन्तमाराध्य निवृत्ताधिकारो ब्रह्मद्यापनपरो वैष्णवे परे ज्योतिषी लयमवाप भारतस्य आनन्दायामजमीढः स च परमवैष्णवो नरसिंहमाराध्य जातपुत्रो धर्मेण कृतराज्यो विष्णुपुरमारुरोह अजमीढस्य सुदेव्यां वृष्णिः पुत्रोऽभवत् सोऽपि बहुवर्षं धर्मेण राज्यं कुर्वन् दुष्टनिग्रहं शिष्टपरिपालनं सप्तद्वीपां पृथिवीं वशे चक्रे वृष्णेरुग्रसेनायां प्रत्यञ्चः पुत्रो बभूव सोऽपि धर्मेण मेदिनीं पालयन् प्रतिसंवत्सरं ज्योतिष्टोमं चकार निर्वाणमपि लब्धवान् प्रत्यञ्चस्य बहुरूपायां शान्तनुः तस्य देवदत्तस्य नन्दारोहणमशक्यं बभूव पुरतः शक्यं च इति श्रीनरसिंहपुराणे सोमवंशवर्णनं नाम 27ोऽध्यायः। अथ 28ोऽध्यायः शान्तनुका चरित्र। भारद्वाज उवाच स्यन्दनारोहणे पूर्वम् अशक्ते शान्तनो कथम् पश्चाच्छक्ते कथं चासीत् तस्य वेतद्वदस्व नः। सूत उवाच भारद्वाज शृणुष्वेतत् पुरा वृत्तं वदामि ते सर्वपापहरं तद्धे चरितं शान्तनो नृणाम्। बभूव शान्तनुर्भक्तो नरसिंहनतरो पुरा नारदोक्तविधानेन पूजयामास माधवम्। नरसिंहस्य देवस्य निर्माल्यं तेन लङ्घितम् राज्ञा शान्तनुना विप्र तस्मास्यन्दनमुत्तमम्। देवदत्तं तदारोढुम् अशक्ता तत्क्षणादभूत्। किमियं मे गतिर्भग्ना सहसा वैरथात्ततः दुःखं चिन्तयत्तस्य सम्प्राप्तो नारदः किलः। किं विषण्णस्थितो राजन् नितिपृष्टः स शान्तनुः। नारदस्तन्न जानामि गतिभङ्गस्य कारणम् इत्युक्तो नारदो ज्ञात्वा तत्कारणं ततः शान्तनुं प्राह राजानं विनयेन यतस्थितः। यत्र क्वापि त्वया राजन् नरसिंहस्य वै ध्रुवम् निर्माल्यो लङ्घितस्तस्मात् रथारोहणकर्मणि गतिर्भग्ना महाराज श्रूयतामत्र कारणम्। अन्तर्वेद्यां पुरा राजन् नासीत् काश्चिन् महामतिः। मालाकरोरविर्नाम्ना तेन वृन्दावनं कृतम् विविधानि च पुष्पार्थं वनानि सुकृतानि वै मल्लिका मालती जाते बकुलादीनि सर्वशः प्रकारमुच्छ्रितं तस्य स्वभूमौ चापि विस्तृतम् अलङ्घ्यमप्रवेश्यं च कृत्वा चक्रे स्वकं गृहं प्रवेश्य तद्वारं भवेन्नान्यत्र सत्तमा। एवं कृत्वा तु वसतो मालाकारस्य धीमतः पुष्पितं तद्वनं त्वासीत् गन्धामोदितदिङ्मुखम् भार्यया सह पुष्पाणि समाहृत्य दिने दिने कृत्वा मालां यथा न्यायं नरसिंहस्य नित्यशः ददौ काश्चिद्विजेभ्यश्च
काश्चिद्विक्रेयपोषणं चक्रे समत्र जीवे च भार्यादेरात्मनस्तथा अथ स्वर्गादुपागम्य इन्द्रपुत्रो रथेन वै अप्सरो गणसंयुक्तो निशिपुष्पाणि संहरेत् तद्गन्धलेप्सु सर्वाणि विचित्याहृत्य गच्छति दिने दिने ऋते पुष्पे मालाकारोऽप्यचिन्तयन् न्याद्वारं वन्यसास्लङ्ग्या प्राकारम् उन्नतम् समस्तपुष्पजातस्य हरणे निशिवे नृणाम् अहं शक्तिं न पश्यामि किमिदं नो परीक्षये इति सञ्चित्य मेधावी जाग्रदात्रौ वने स्थितः तथैवागत्य पुष्पाणि सङ्गृहीत्वा गतः पुमान् तं दृष्ट्वा दुःखितो तेव माल्यजीवे वने भवत् ततो निन्द्रां गतः स्वप्ने दृष्टवांस्तं नृकेसरीं तद्वाक्यं श्रुतवांश्चैव निर्माल्यं मम पुत्रकः आनीय क्षिप्यतां क्षिप्रं पुष्पारामसमेपतः इन्द्रपुत्रस्य दुष्टस्य नान्यदस्ति निवारणम् अपि श्रुत्वा हरिर्वाक्यं नरसिंहस्य धीमतः बुद्ध्वा नीयतु निर्माल्यं तथा चक्रे यथोदितं सोऽप्यागत्य यथा पूर्वं रथेनालक्षितेन तु रथादुत्तीर्य पुष्पाणि विचिन्वंस्तद्भुवि स्थितं निर्माल्यं लङ्घयामास इन्द्रसूनुरनिकृष्टता ततस्तस्य न शक्ति स्यात् रथारोहणकर्मणि उक्ता सारथिना चैव रथस्यारोहणे तव नरसिंहस्य निर्माल्य लङ्घने नास्ति योग्यता गच्छामि दिवमेवाहं त्वं भूम्यां वसमारुह तेनैव मुक्तो मतिमा तमाह हरिनन्दनः पापस्य नोदनं त्वत्र कर्मणा येन मे भवेत् तदुक्त्वा गच्छ नाकत्वं कर्मास्मान् सारथे द्रुतं सारथिरुवाच रामसत्रे कुरुक्षेत्रे द्वादशाब्दे तु नित्यशः द्विजोच्छिष्टापनयनं कृत्वा त्वं शुद्धिमेष्यते इत्युक्त्वासो गतः स्वर्गं सारथिर्देवसेवितम् इन्द्रसूनुः कुरुक्षेत्रं प्राप्तः सारस्वतं तटम् रामसत्रे तथा कुर्यात् द्विजोच्छिष्टस्य मार्जनम् पूर्णे 12मे वर्षे तमोचो शङ्किता द्विजाः कस्त्वं ब्रूहि महाभाग नित्यमुच्छिष्टमार्जकः न भुञ्जसे च न सत्रे शङ्का नो महते भवेत् इत्युक्ता कथयित्वा तु यथा वृत्तमनुक्रमात् जगाम त्रिदिवं क्षिप्रं रथेन तनयो हरेः तस्मात् त्वमपि भूपाल ब्रह्मणोच्छिष्टमादरात् मार्जनं कुरु रामस्य सत्रे 12 वार्षिके ब्राह्मणेभ्यः परं नास्ति सर्वपापहरं परम् एवं कृते देवदत्तस्यन्दनारोहणे गतिः भविष्यति महीपाल प्रायश्चित्ते कृते तव अत ऊर्ध्वं च निर्माल्यं मा लङ्घय महामते नरसिंहस्य देवस्य तथान्येषां दिवोकसाम् इत्युक्ता शान्तनुस्तेन ब्राह्मणोच्छिष्टमार्जनं कृतवान् 12 तु आरुरोह रथं च तम् एवं पूर्वमशक्ति स्यात् रथारोहे मक्षिक्षितः पश्चात् तस्यैव विप्रेन्द्र शक्तिरेव मजायत एवं ते कथितो विप्र दोषो निर्माल्यलङ्घने पुण्यं तथा द्विजानां तु प्रोक्तम् उच्छिष्टमार्जने भक्त्या द्विजोच्छिष्टमिहापमार्जये चुचिर्नरो यः सुसमाहितात्मना स पापबन्धं प्रविहाय भुङ्क्ते गवां प्रदानस्य फलं दिवि स्थिता
इति श्रीनृसिंहपुराणे शान्तनुचरितं नाम 8विंशोऽध्यायः।